ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं चतुष्षष्टितमं दशकं गोविन्दपट्टाभिषेकवर्णनम्। आलोक्य शैलोद्धरनातिरूपं प्रभावमुच्चैस्तव गोपलोकाः। विश्वेश्वरन् त्वाम् अभिमत्य विश्वे नन्दं भवज्जातकमन्वपृच्छन्। गर्गोदितो निर्गतितो निजाय वर्गाय तातेन तव प्रभावः। पूर्वाधिकस्त्वय्यनुरागयेषाम् ऐधिष्ठतावद्बहुमानभारः। ततो वमानोदिततत्त्वबोधः सुराधिराजः सह दिव्यकव्या। उपेत्य तुष्टावसनष्टगर्वः स्पृष्ट्वा पदाब्जं मणिमौलिना ते। स्नेहस्नुतैस्त्वां सुरभिः पयोभिः गोविन्दनामाङ्कितमप्यषिञ्चत्। ऐरावतोपाहृतदिव्यगङ्गा पाथोभिरिन्द्रोऽपि च जातहर्षः। जगत्त्रयेशे त्वयि गोकुलेशे तथाभिषिक्ते सति गोपवाटः। नाकेऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रपेदे भवतः प्रभावात्। कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण। नीतस्तमानेतुमगाः पुरीं त्वं तां वारुणीं कारणमर्त्यरूपः। ससम्भ्रमन्तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्य तातम्। उपागतस्तत्क्षणमात्मगेहं पिता वदत्तच्चरितन्निजेभ्यः। हरिर्विनिश्चित्य भवन्तमेतान् भवत्पदालोकनबद्धतृष्णान्। निरीक्ष्य विष्णो परमं पदं तत् दुरापमन्यैस्त्वमदीदृशस्तान्। स्फुरत्परानन्दरसप्रवाहः प्रपूर्णकैवल्य महापयोधौ। चिरन्निमग्नाः खलु गोपसङ्घास्त्वयैव भूमन् पुनरुद्धृतास्ते। करबदरवदेवन् देवपुत्रावतारे निजपदमनवाप्यं दर्शितं भक्तिभाजां। तदिह पशुपरूपी त्वं हि साक्षात् परात्मा। पवनपुरवासिन् पाहि मामामयेभ्यः। इति श्रीमन्नारायणीये गोविन्दपट्टाभिषेकवर्णनं नाम चतुष्षष्टितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा।